इयम् आकाशवाणी सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचकः कृष्णप्रसादोपाध्यायः। आदौ मुख्यवार्ताः। SIR इति विषये संसदः सदने बाधिते, विरोधेन उभयसदने स्थगिते च। विपक्षीयदलपक्षतः सर्वोच्चन्यायालयस्य पूर्वन्यायाधीशः बी सुदर्शन रेड्डीवर्यः उपराष्ट्रपतिपदाय नामाङ्कितः। प्रधानमन्त्री एनडीए संसदीयदलस्य सभायाम् उपराष्ट्रपतिपदस्य अभ्यर्थीभूतं सीपी राधाकृष्णन् इत्यस्य परिचयं कारयित्वा सर्वसम्मतं प्रार्थितवान्। राष्ट्रिय सुरक्षा परामर्शकः अजीत डोभालः चीनस्य विदेशमन्त्री वांग यी च दिल्लीनगरे 24तमं सीमा वार्तालापं कृतवन्तौ। अपि च क्रिकेट क्रीडायाम् एशिया कप इत्यस्मै भारतीयदलस्य घोषणा कृता। सूर्यकुमार यादवः भारतीय T20 इति दलस्य नेतृत्वं करिष्यति। अथ वार्ताः विस्तरेण। अद्य संसदः उभयसदनयोः कार्याचरणं बिहारराज्ये मतदातासूच्यां विशेषगहन संशोधनेति विषये स्थगितम्। ततः पूर्वं लोकसभायाः कार्यं त्रिवारं स्थगितम्, राज्यसभायाः कार्यं च एकवारं स्थगितम्, ततः परं दिनपर्यन्ताय च स्थगितम्। अपराह्ने 4 वादने तृतीयस्थगनानन्तरं यदा लोकसभायाः उपवेशनम् अभवत् तदा विपक्षस्य सांसदाः मध्यसभामागत्य SIR इति विषयमवलम्ब्य कोलाहलं कृतवन्तः। मध्यकोलाहले एव लोकसभायां भारतीय प्रबन्धन संस्थानानाम् अस्य वर्षस्य संशोधनात्मक विधेयकं स्वीकृतम्। विधेयकस्यास्य अङ्गीकरणानन्तरम् अध्यक्षः सभां दिनपर्यन्ताय स्थगितवान्। प्रधानमन्त्रिणा नरेन्द्रमोदिना अद्य एनडीए दलपक्षतः उपराष्ट्रपतिपदस्य अभ्यर्थिनः सीपी राधाकृष्णन् वर्यस्य सर्वसम्मत्या निर्वाचनाय सर्वाणि राजनैतिकदलानि विपक्षिणश्च समाहूतः। अद्य प्रातः देहल्याम् एनडीए संसदीय पक्षस्य सभायां श्रीमोदी श्रीराधाकृष्णवर्यम् एनडीए सांसदानां समक्षं परिचाययत्। तस्य दीर्घं सार्वजनिकजीवनं समुल्लेखयन् उक्तवान् यत् सः संसदः सदस्यत्वेन राज्यपालरूपेण च विभिन्न क्षमताधायीनि कार्याणि अकरोदिति। सभायाः अनन्तरं प्रसारमाध्यमैः सह वार्तालापं कुर्वन् संसदीय कार्यमन्त्री किरेण रिजिजुः अवदत् यत् उपराष्ट्रपतिनः निर्वाचने सर्वाणि राजनैतिकदलानि तेषां सर्वेऽपि सांसदाश्च सर्वसम्मत्या राधाकृष्णन्वर्यं समर्थयितुं प्रधानमन्त्री आवाहयदिति। हम चाहते हैं कि एक साथ मिलकर के उपराष्ट्रपति जी का चुनाव में सर्वसम्मति से राधाकृष्णन जी का सपोर्ट करें तो हमारा लोकतंत्र के लिए भी, हमारा देश के लिए भी और राज्यसभा को संचालन करने में भी बहुत उपयोगी होगी। तो पार्लियामेंट्री पार्टी के बैठक में सब पार्टी ने आदरणीय प्रधानमंत्री जी को भी धन्यवाद दिया कि बहुत ही अच्छा इंसान को उपराष्ट्रपति जी का चुनाव के लिए उम्मीदवार के रूप में उतारा गया है। सः अवदत् यत् राधाकृष्णन्वर्यः कस्मादपि विवादात् दूरस्थो भूत्वा सरलं जीवनं यापयदिति। उपराष्ट्रपतिपदस्य निर्वाचनं सम्पूर्णदेशाय आनन्दस्य विषयो भविष्यतीति मन्त्री उक्तवान्। एतदतिरिच्य कांग्रेसपक्षस्य अध्यक्षः मल्लिकार्जुन खड़गेवर्यः अद्य सर्वोच्चन्यायालयस्य पूर्वन्यायाधीशं बी सुदर्शन रेड्डी इत्यमुम् INDIA समूहात् उपराष्ट्रपतिपद निर्वाचनस्य अभ्यर्थी इति अघोषयत्। Sudarshan Reddy Garu is one of the India's most distinguished and progressive jurists. He has had a long and eminent legal career, including as Judge of the Andhra Pradesh High Court, Chief Justice of Guwahati High Court and Judge of the Supreme Court. He has been a consistent and courageous champion of social, economic and political justice. संस्कृतवार्तायाः संस्करणमिदम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव कार्यक्रमोऽयम् आकाशवाण्याः www.newsonair.gov.in वेबसाइट इत्यत्र अथ न्यूज ऑन एआईआर मोबाइल ऐप इत्यत्र अपि उपलब्धो भविष्यति।
राष्ट्रिय सुरक्षा परामर्शदः अजीत डोभालः चीनदेशस्य विदेशमन्त्री वांग यी इत्येतौ अद्य नवदेहल्यां भारत चीन सीमा विवादेति विषये 24तमं विशेष प्रतिनिधिस्तरां चर्चां कृतवन्तौ। डोभालः गत नवमासेषु सीमायां स्थितिः परिष्कृतेति अवोचत्। सः प्रधानमन्त्रिणः मोदिनः SCO शिखरसम्मेलने आगमनात् पूर्वम् इतोऽपि प्रगतिः भविष्यतीति आशां प्रकटितवान्। राजस्थानस्य कोटाबून्दीति नगरे ग्रीनफील्ड विमानस्थानकस्य विकासाय मन्त्रिपरिषत् अनुमोदनम् अददात्, यस्य अनुमानितव्ययः 1,सहस्राधिककोटिरूप्यकाणि अस्ति। परियोजनायां 20,000 वर्गमीटर परिमितक्षेत्रे विस्तृतस्य टर्मिनल भवनस्य निर्माणम् अन्तर्निहितमस्ति। ग्रीनफील्ड एयरपोर्ट नया एयरपोर्ट बनेगा, कोटा बूंदी एयरपोर्ट। स्टेट हाईवे 70 से जाके NH52 और ये कोटा देवली बाईपास, यहाँ पे देखे तो एक बड़ा पैच आइडेंटिफाई हुआ है, जो कि कोटा बूंदी ग्रीनफील्ड एयरपोर्ट नया बनेगा। करीब 20,000 स्क्वायर मीटर की टर्मिनल बिल्डिंग बनेगी, 3,200 मीटर का रनवे बनेगा, 1,000 एकड़ जमीन राजस्थान सरकार इसके लिए फ्री ऑफ कॉस्ट दे रही है और करीब 1,507 करोड़ रुपए का इन्वेस्टमेंट इसमें आएगा। कैपेसिटी इसकी होगी 2 मिलियन पैसेंजर्स पर एनम। कोटानगरं राजस्थानस्य औद्योगिक राजधानीति मन्यते। कोटानगरं भारतस्य शैक्षणिक प्रशिक्षण केन्द्ररूपेणापि प्रसिद्धमस्ति। शैक्षणिक औद्योगिक क्षेत्रेषु अस्य प्रामुख्यमस्ति। अद्यापराह्ने नवदेहल्यां प्रसारमाध्यमैः सह वार्तालापं कुर्वन् सूचना प्रसारण मन्त्री अश्विनी वैष्णवः अवदत् यत् मन्त्रिमण्डलेन ओडिशा राज्याय अपि प्रायशः 7.8 लक्षकोटिरूप्यकाणां व्ययेन षण्मार्गीय मुद्रिका पथनिर्माणमपि अनुमोदितमस्ति। अयं भुवनेश्वर उपमार्गः कटक भुवनेश्वर खोर्धा नगरेषु बृहद् वाणिज्यिक यातायातम् अपसार्य ओडिशा राज्याय पूर्वराज्येभ्यश्च महत्वपूर्णं लाभं प्रदास्यति। 6 लेन एक्सेस कंट्रोल रिंग रोड कटक और भुवनेश्वर के लिए, कोलकाता से चेन्नई का जो गोल्डन क्वाड्रिलेटरल का जो NH16 का हिस्सा कटक और भुवनेश्वर के बीच में से निकलता है, ऑब्वियसली वहां पे काफी कंजेशन है, तो लंबे टाइम से एक डिमांड थी कि इसकी एक रिंग रोड बने जिससे कि ट्रैफिक का फ्लो एक अलग तरीके से ठीक से हो। तो ये प्लानिंग की गई है। कटक से थोड़ा सा ऊपर टांगी से लेके भुवनेश्वर और खुर्दा को बाईपास करने के बाद में रामेश्वर पे आके ये जुड़ेगा। तो एक तरीके से पूरा इसका ये रिंग रोड बना, बहुत ही इम्पोर्टेंट प्रोजेक्ट है। भारतीय विदेश सेवाधिकारित्वेन प्रशिक्षवः अद्य राष्ट्रपतिभवने राष्ट्रपतिपदासीनया द्रौपदी मुर्मू इत्यनया सह मिलितवन्तः। तान् सम्बोधयन्ती राष्ट्रपतिः अवदत् यत् भारतस्य कूटनीतिः 47,200तमवर्षपर्यन्तं विकसितराष्ट्रस्य लक्ष्यदृष्ट्या संग्रहीता भवेदिति। सा अधिकारिभ्यः वैश्विकदृष्टिकोणेभ्यः मुक्ताः सन्तः शान्तिः, बहुलवादः, संवादः इत्यादीनां सभ्यताविषयकमूल्यानां समर्थनं कर्तुम् आग्रहम् अकरोत्। सा विदेशेषु भारतस्य परम्परायाः प्रचारे सांस्कृतिककूटनीतेः वर्धमानां भूमिकाम् अपि अवोचत्। राज्यसभायां खनिजागाराणां विकासविनिमयोः संशोधनात्मके विधेयक 25,200 इति विषये अद्य चर्चा आरब्धा। विधेयकमिदम् अद्य विद्यमानागाराधिकारपत्रेषु खनिजानां संयोजनं सुलभं च कर्तुं राष्ट्रिय खनिजान्वेषणन्यासस्य व्याप्तिं विस्तारयितुं च प्रयतते। अंगारखनिजमन्त्री जी किशन रेड्डी इत्येषः अवदत् यत् अस्य विधेयकस्य उद्देश्यं महत्वपूर्ण खनिजोपलब्धतां सुनिश्चितकरणेन सह अस्मिन् क्षेत्रे प्रगतिः, पारदर्शिता च भवेदित्यस्ति। अद्य किश्तवाड़ जनपदस्य चिशोटिग्रामे मेघस्फोटात् मृतानां संख्या 64 यावत् वर्धितास्ति। साहाय्योद्धारदलानि एकस्याः महिलायाः मृतशरीरम् अधः प्राप्तवन्तः। भग्नावशेषस्य अधः शरीरस्य एकः भागः अपि प्राप्तः, यः पूर्वं प्राप्तेन पीडितेन सह सम्बद्धः अस्तीति मन्यते। प्रधानमन्त्रिणा नरेन्द्रमोदिना भविष्यत्कालीयाभियानस्य नेतृत्वं कर्तुं भारते अन्तरिक्षयात्रिकाणां विशालसमूहस्य निर्माणस्य आवश्यकता प्रकाशिता। मोदीवर्यः ह्यः नवदेहल्यां ग्रुप कैप्टन शुभांशु शुक्लेन सह वार्तालापं कुर्वन् एतद् वक्तव्यं दत्तवान्। भारतस्य निकषद्दलनायकः शुभमन गिलः एशिया कप क्रीडायै उपनायकरूपेण नियुक्तोऽस्ति। सूर्यकुमार यादवः भारतीयदलस्य T20 इति दलस्य नेतृत्वं निरन्तरं करिष्यति। बीसीसीआई इत्यस्य प्रमुखः चयनकर्ता अजित अगरकरः पत्रकारसम्मेलने एतत् उक्तवान्। अष्टदलानां एशिया कप T20 प्रतियोगितायाः आयोजनम् आबुधाबी दुबई नगरयोः सेप्टेम्बर 9 तः 28 दिनाङ्कपर्यन्तं भविष्यति इति वार्ताः।